जपाकुसुम संकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। अथ श्री आदित्य हृदय स्तोत्रम्। ओं ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य दृष्टुमभ्यागतो ऋणम् उपगम्याब्रवीद् राममगत्यो भगवान् सदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरेण वत्स समरे विजयशिषि आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनम् जयावहं जपं नित्यमक्षयं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनमायुरवर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति खगस्थिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्द प्रजापतिः महेन्द्रो धनुधः कालो यमशो मोहमावति पितरो वसवः साध्याय सुनो मरुतो मनुः वायुर्वहिनी प्रजा प्राणः ऋतुकर्ता प्रभाकरः आदित्य सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्व सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमरो मन्थनः शम्भो त्वष्टा मार्तण्डकोशमान् हिरण्यगर्भाशिशिरस्तपनवस्करो रविः अग्निगर्भोदिते पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेदिरग्गुजीसामपारगः घर्णवृष्टिरपामिद्रविन्दवीधि प्लवङ्गः आतपी मङ्गली मृत्युपिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तसर्वो भवोद्भव नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमाय यात्रये नमः ज्योतिर्गणानां पतये दिनाधे पतये नमः जयाय जयभद्राय हरवश्याय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः